सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधा सहायमतिसुन्दरमन्दहासं वातालये शमनिशं हृदि भावयामिं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगसत्यानगम्यं वन्दे विष्णुं भोवयहरं सर्वलोकैकनाथं नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्रितमुद्राभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां वागर्ताविव सम्पृक्तो वागर्तप्रतिपत्तके जगतः पितरो वन्दे पार्वती परमेश्वरौ अनन्यत्राणैः प्रवणहृतये देवि दिशमे धनं धान्यं सौख्यं हरिचरणभक्तिं च विनयम् असूयामात्सर्याद्यनुपम मनोरोगशमनप्रवीणां वाणीं सल्पकरपरमाह्लादजननीं भगवति परदेवधे प्रसीदत् त्रिपुरहरप्रियवल्लभे भवानीम् अशरणमधीदीनमानदं मां सकृतवलोकय श्रीदलैरपाङ्गैः प्रधाननं कुङ्कुमरक्तवर्णं महामतिं दिव्यमयूरवाहनं रुद्रस्य सूनं सुरसैन्यनादं गुहं सदाहं शरणमहं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखाम्